विश्वं देव सवितर्तुर्तानि परासु वा यद्भद्रं तन्न आसु वा वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् श्रौत्रार्हन्ति चणैर्वण्यैर्महर्षिभिर्हरतिकं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम् पूर्वार्धे कथितास्तुल्यपञ्चमः अध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः नमः पाणिनिकाध्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकृतृभ्यो ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र सप्तविंशः पाठः गतपाठः प्रवृत्तः आसीत्। अस्मिन् सप्तविंशे पाठे तत्र आदौ तावत् सूत्रं पठितं वयसि च। तत्र उक्तम् उद्यमनार्थम् इदं सूत्रम्, अर्थात् वयो वयो वाचके अर्थे अथवा वयोबोधके अर्थे अथवा आयुर्बोधके अर्थे गम्यमाने तत्र उद्यमने च गम्यमाने अच् प्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः आसीत्। कवचहरः कुमारः इति उदाहरणं साधितम्। ततः आङ्गिताच्छील्ये इति सूत्रं पठितम्। आङ् उपसर्गे सति ताच्छील्ये अर्थात् तत्स्वभावता इति अर्थे गम्यमाने सुबन्ते कर्मणि उपपदे हृधातोः अच् प्रत्ययः भवति इति अस्य अर्थः च अस्माभिः दृष्टः। पुष्पाणि आहरति तच्छीलः पुष्पाहरः इति उदाहरणं साधितम्। ताच्छील्ये किं भारहारः, अत्र ताच्छील्यार्थः न भवति, अतः अण् एव भवति इति चापि पठितम्। ततः सूत्रं पठितम् अर्हः, अस्य अर्थः पठितः। अर्हतेः अच् स्यात् कर्मण्युपपदे एषः अणः अपवादः भवति इति। एकक्षणम्। आम्, ततः पूजार्हा ब्राह्मणी इति उदाहरणं तत्र अस्माभिः साधितम्। आम्, तदनन्तरं तत्र सूत्रं पठितं स्तम्भकर्णयोरमिजपोः इति। अ, तत्र स्तम्भार्थे करणार्थे च क्रमशः रम् धातोः जप धातोः च तत्र अच् प्रत्ययः भवति इति अस्माभिः अस्य सूत्रस्य अर्थः दृष्टः। अत्र कर्ण नाम स्तम्भार्थे करणार्थे इति न, स्तम्भ इति उपपदे सति कर्ण इति उपपदे च सति प्रत्ययः भवति इति पठितम्। उदाहरणं साधितं
स्तम्भे रमः किञ्च कर्णे जपः। परन्तु अत्र कश्चन अर्थगतः विशेषः दृष्टः। एकक्षणम्। आम्, अर्थगतः कः विशेषः दृष्टः इति चेत् हस्तिसूचकयोरिति वक्तव्यम् इति। नाम स्तम्भ उपपदे सति रन्धातोः अच् प्रत्ययः हस्त्यर्थे गम्यमाने एव, कर्ण इति उपपदे सति जपधातोः अच् प्रत्ययः सूचकार्थे गम्यमाने एव इति पठितम्। अत्र सप्तम्याः अलुक् यः पूर्वं पठितः स च स्मृतः। तत्पुरुषे कृतिबहुलम् इति वा हरदन्तात् सप्तम्याः संज्ञायाम् इति वा तत्र ज्ञेः अलुक् भवति इति पठितम्। अग्रे अत्र सूत्रमधुना पठनीयमस्ति। एतावान् विषयः अस्माकं गते पाठे प्रवृत्तः। एषः तत्र सप्तविंशः पाठः अस्माकं क्रमे प्रवृत्तः अभूत्। अधुना तावत् अस्माकं क्रमे पूर्वकृदन्तप्रकरणस्यास्य अष्टविंशतितमः पाठः आरब्धः भवति। अष्टाविंशतितमः पाठः आरब्धः भवति। सूत्रमस्ति शमिधातोः संज्ञायाम् इति। अस्य सूत्रस्य पदच्छेदमादौ पश्येम। अत्र शमि इति सप्तमी विभक्तेः एकवचनान्तं पदं भवति। धातोः एतत्तु तत्र पञ्चम्यन्तं भवति, संज्ञायाम् इति सप्तम्यन्तं भवति। कः अर्थः सूत्रस्य इति चेत् सरलः एव। शम् इति किञ्चन अव्ययं भवति, कल्याणार्थकम्। तस्मिन् उपपदे सति धातोः यः कोऽपि धातुः भवतु नाम तत्र अच् प्रत्ययः भवति कर्तृर्थे, परन्तु संज्ञा गम्यमाना स्यात् इत्यपि अस्ति। संज्ञा नाम नाम, आख्या, अभिधानम्, तदा एव नान्यथा इति सूत्रस्य अर्थः। धातोः प्रत्ययः परश्चेते अधिकारः अत्र यथावत् अनुवर्तन्ते, यथा पूर्वमनुवर्तन्ते स्म तद्वत् अत्रापि। तर्हि शम्भवः शंवदः इति उदाहरणद्वयं साधयामः। तर्हि अत्र शम्भवति इति अर्थे शम् इति उपपदे सति भू इति धातोः शमिधातोः संज्ञायाम् इत्यनेन अच् प्रत्ययः क्रियते। शम् भू अच् अचः अ अवशिष्यते। सार्वधातुकार्धधातुकयोः इत्यनेन भू एतस्य ऊकारस्य गुणः। शम् भो अ एचो यवायावः इत्यनेन अवादेशः। शम् भव अ मेलनेन शम्भव। विभक्तिकार्यं कुर्मश्चेत् शम्भवः इति रूपं सिद्धं भवति। शङ्करस्य नामान्तरम् इदं भवति, संज्ञा भवति काचित्। एवं संवदः, संवदति इति संवदः। अत्र शम् इति उपपदे सति वद धातोः अच् प्रत्ययः भवति। शं वद अ मेलनेन संवद। विभक्तिकार्यं कुर्मश्चेत्
संवदः इति रूपं सिद्धं भवति। संवदः नाम तादृशः कश्चन जनः यः शम् एव वदति, नाम कल्याणकारकम् एव किमपि वचनं वदति। तादृशस्य जनस्य संज्ञाविशेषः एषः भवति संवदः इति। सूत्रस्य अर्थः उदाहरणम् उदाहरणद्वयमत्र दत्तमस्ति। तदिदम् अवगतं यदि तर्हि अत्र कश्चन चिन्त्यमानः सिद्धान्तः स्पष्टः भविष्यति। अतः सिद्धान्तम् अग्रिमं भवन्तः सावधानेन शृण्वन्तु। आम्, पश्यन्तु। आदौ पङ्क्तिं पठामि। पुनर्धातुग्रहणं बाधकविषयेऽपि प्रवृत्त्यर्थम् क्रियो हेत्वादिषु टो मा भूत् शङ्करानाम परिव्राजिका इति अस्ति अग्रपश्यन्तु। शङ्करानाम परिव्राजिका तच्छीला इति। अस्तु, एतत्तु मया सामान्यतया पङ्क्तिपाठः कृतः। इदानीमत्र पूर्वपक्षः श्रोतव्यः। सः पूर्वपक्षः यदि बुद्धौ अस्ति तर्हि समाधानम् अवगतं भवति। पूर्वपक्षे कश्चन प्रश्नः भवति अथवा काचित् समस्या उत्पादिता भवति अथवा काचित् समस्या उत्थापिता भवति। पश्यन्तु, पूर्वपक्षः कः अस्ति इति चेत् प्रकृते अ, धातोः इति अधिकारे एतत् सूत्रं पठितम् अस्ति। किम्? शमिधातोः संज्ञायाम् इति। हम्म। तर्हि धातोः इति तृतीयाध्यायस्य प्रथमे पादे अधिकारः कृतः एव अस्ति खलु। एवञ्च तत्र उक्तं यत् तृतीयाध्यायस्य समाप्तिं यावत्, नाम चतुर्थः पादः तृतीयाध्यायस्य अष्टाध्याय्यां यः वर्तते तत्समाप्तिं यावत् धातोः इति अधिकारः गच्छति। पृथक्तया सूत्रं कृतम् अस्ति। तेनैव स्पष्टता भवति यद् धातोः एते कृतप्रत्ययाः भवन्ति। तर्हि प्रकृते अपि सः अधिकारः सम्बद्धः भवत्येव खलु। नाम शमि उपपदे सति संज्ञायां गम्यमानायां कस्माच्चित् धातोः अच् प्रत्ययः भवति इत्येष अर्थः लब्ध एव भवति खलु। तर्हि अस्मिन् सूत्रे धातोः इति ग्रहणं किमर्थं कर्तव्यम्? व्यर्थं खलु। द्विरुक्तिः खलु। गौरवं खलु। गौरवं तु वैयाकरणानां नेष्टम्। अत एव वदन्ति अर्धमात्रालाघवेन पुत्रोत्सवं मन्यन्ते वैयाकरणाः इति। अर्धमात्रालाघवे सत्येव महान् सन्तोषः वैयाकरणानां पुत्रोत्सववत् हर्षः जायते, तथा तत्र लाघवे प्रयोजनं पश्यन्ति। अत्र तु धातोः इति एतादृशं गुरुभूतं पदं किमर्थं कृतम्? तर्हि धातोः इति अधिकारेणैव सिद्धे किमर्थं पुनः अत्र धातोः इति पदग्रहणम् इत्यस्यां जिज्ञासायां तत्र उच्यते। सिद्धे सति आरभ्यमाणः विधिः नियमाय भवति। नाम धातोः प्रत्ययविधानं कर्तव्यम् इति विषयः सिद्धः एव अस्ति खलु। पुनरपि धातोः इति ग्रहणं कृतं सूत्रकारेण इति
अत्र सूत्रकारस्य किमपि विवक्षितम् अस्ति। किं तत् विवक्षितम् इति चेत् तत् अधुना अग्रे कथयति भट्टोजिदीक्षितमहोदयः। पुनर्धातुग्रहणं नाम धातोः इति अधिकारः अत्र लभ्यते एव, तथापि पुनः सूत्रे धातोः इति ग्रहणं कृतमस्ति बाधकविषये अपि। नाम अत्र अच् प्रत्ययस्य बाधकः कश्चन प्रत्ययः अस्ति। हम्म? तस्य बाधकप्रत्ययस्य विषये अपि। हम्म? नाम बाध्यबाधकभावः भवति खलु व्याकरणे। उत्सर्गापवादव्यवस्था भवति। शमिधातोः संज्ञायाम् इत्यनेन यः अच् प्रत्ययः उक्तः वर्तते अथवा यः अच् प्रत्ययस्य प्रसङ्गः प्रकृते जायमानः अस्ति तस्य कश्चन बाधकः अग्रे भवति, अपवादः भवति। उत्सर्गापवादव्यवस्थया एव समग्रमपि व्याकरणं चलति, न केवलं व्याकरणं, समग्रम् अपि प्रपञ्चं वयम् उत्सर्गापवादाधीनं तत्र गतिं कुर्वन्तं द्रष्टुं शक्नुमः। केवलं शास्त्रे एव न, लोके अपि उत्सर्गापवादव्यवस्था भवति। कश्चन सामान्येन नियमः क्रियते, क्वचित् लक्ष्यसिद्ध्यर्थं तस्य अपवादाः अपि निर्मीयन्ते। आम्, एवं तर्हि पुनः धातोः इति ग्रहणं कृतमस्ति तद् ज्ञापयति यत् अच् प्रत्ययस्य बाधकः कश्चन प्रत्ययः अग्रे वक्ष्यते, टप् प्रत्ययः। कः प्रत्ययः? ट इति प्रत्ययः। सः अच् प्रत्ययस्य अपवादः। त्रिबाधकविषयेऽपि प्रवृत्त्यर्थं नाम तस्य टप् प्रत्ययस्य बाधकभूतस्य, नाम कस्य बाधकः सः? अच् प्रत्ययस्य बाधकः। बाधकभूतस्य अच् प्रत्ययस्य यः विषयः सः कः विषयः? तत् किञ्चित् वयम् अधुना उदाहरणे ज्ञास्यामः। अपि च टप् प्रत्यय विधायकं यत्तत् सूत्रं, तस्य सूत्रस्य किञ्चित् अर्थं दृष्ट्वा ज्ञास्यामः। बाधकविषयेऽपि प्रवृत्त्यर्थम्। एतत् केनचन अत्र हस्तेन लिखितमस्ति, अत्र अवधानं मा कुर्वन्तु, अनपेक्षितम्। पश्यन्तु, प्रवृत्त्यर्थम्। तत्र अ, अग्रे अच् प्रत्ययस्य बाधकः यः प्रत्ययः तस्य यः विषयः तस्मिन् विषये अपि एषः अच् प्रत्ययः एव भवतु। तस्मिन् विषये गम्यमाने अच् प्रत्ययस्य बाधः टप् प्रत्ययेन न भवतु इत्येतदर्थम् अत्र धातोः इति ग्रहणम् अतिरिक्तं यत् कृतं वर्तते तत् सिद्धे सत्यपि कृतं सत् ज्ञापयति यत् प्रकृते बाधकविषयेऽपि अच् एव भवति, सः बाधकः टप् प्रत्ययः न भवति इति एषः सिद्धान्तः। तर्हि इदानीम् अच् प्रत्ययस्य कः सः अपवादः इति जिज्ञासा सामान्यतया भवतां मनस्सु उत्पन्ना स्यादेव। किञ्च कश्च तस्य अपवादस्य विषयः यस्मिन् अपवाद यस्मिन् यस्मिन् विषये गम्यमाने तत्र ट न अजेव अपेक्षितः। तर्हि तत्र किञ्चित् हिण्ट् ददाति, पश्यन्तु। क्रियो हेत्वादिषुटो मा भूत्। हि तदर्थमधुना आदौ एतत् सूत्रमेकमस्ति। क्रियो हेतुताच्छील्यानुलोम्येषु इति एकं सूत्रम् अस्ति। तत् सूत्रं किञ्चित् दृष्ट्वा गच्छामः। एतावता श्रुतः यः पूर्वपक्षः श्रुतश्च यः किमित्युच्यते सिद्धान्तः तं मनसि स्थापयामः। एतस्य सूत्रस्य किञ्चित् दर्शनं कुर्मः। यतोहि अस्य सूत्रस्य ईषत् अर्थविचारात् ऋते तत्र अवगमनं न शक्यते। अतः एकक्षणं मया तत्र भाषा अस्ति खलु, तथा किमर्थं न दर्श्यते।
अस्तु चिन्ता नास्ति। क्रियो हे तथा छील्यानुलोमेषु अत्र पश्यन्तु। अस्य अर्थं पश्यन्तु काशिकायां। कर्मण्युपपदे कर्म उपपदमपेक्षितं। करोतेः किमपि कर्मण्युपपदे सति कृधातोः करोतेर्धातोः अर्थात् कृधातोः टप् प्रत्ययः भवति। केषु केषु अर्थेषु? हेतौ अर्थात् कारणार्थे गम्यमाने, ताच्छील्ये अर्थात् तत्स्वभावता इति अर्थे गम्यमाने, आनुलोम्ये अनुलोमता इति अर्थे गम्यमाने। सम्यक्। एतद् एषः एतस्य अर्थः भवति। अत्र एकम् उदाहरणं पश्यतु। शोककरी विद्या। शोक इति उपपदे सारी क्षन्तव्यं, विद्या न, कन्या। विद्या तु सर्वदापि सुखकरी एव भवति। हा, तद् मया अत्र दृष्टिः पतिता, अतः तद् इतस्ततः मेलनं जातम् आसीत्। किमपि एकं पश्यतु, शोककरी कन्या अथवा शोककरः शोककरी राक्षसी इत्यपि भवितुम् अर्हति। आ, तर्हि शोकम् इति उपपदे सति कृ धातोः टप् प्रत्ययः भवति। शोक कृ ट एतस्य अ अवशिष्यते, टकारस्य चुटु इत्यनेन इति संज्ञा भवति। ततः सार्वधातुकारधातुके इत्यनेन गुणः भवति। शोक कर् अ शोककर इति अकारान्तशब्दः सिद्धः भवति। ततः परम् अत्र किमित्युच्यते, शोककरशब्दः टिदन्तः टप्रत्ययः अस्ति अत्र इति कारणतः, अतः टिड्ढाणैलोयसजगनैमात्र चिते भ्रक्टङ्कैङ् इत्यनेन ङी प्रत्ययः भवति। ङीपः प्रसक्त्या शोककरी इति रूपं सिद्धं भवति। एवमेव ताच्छील्यार्थे यशस्करी विद्या इति रूपं सिद्धं भवति इति अस्ति। आनुलोम्यार्थे तु कुलकरं धनम् इति दत्तम् अस्ति। स्त्रीलिङ्गे अपि उदाहरणं भवितुम् अर्हति, द्रष्टव्यम्। अस्तु, सामान्येन अर्थः चर्चितः। तर्हि अत्र ताच्छील्यार्थम् एकं पश्यन्तु। अत्र आगच्छन्तु अधुना। हम्म, अत्र पश्यन्तु। क्रियो हेत्वादिषु टोमा भू नाम शम् इति उपपदे सति कृ धातोः ये त्रयः अर्थाः अधुना अस्माभिः सामान्येन दृष्टाः। हेत्वर्थः, ताच्छील्यार्थः, आनुलोम्यार्थश्च। अस्मिन् अर्थे गम्यमाने टप् प्रत्ययः न भवेत्। एतदर्थं पुनः धातोः इति ग्रहणं कृतमस्ति। नाम अच् प्रत्ययस्य बाधकः एषः टप् प्रत्ययः अस्ति, परन्तु अन्यत्र अन्यत्र अच् प्रत्ययस्य बाधं कृत्वा टप् प्रत्ययः तिष्ठतु नाम, परन्तु शम् इति उपपदे सति कृ धातोः टप् प्रत्ययः अपवादभूतः न तिष्ठति अत्र धातोः इति ग्रहणसामर्थ्यात्। समीचीनम्। तेन किं सिद्ध्यति? तेन शङ्करा इति रूपं सिद्ध्यति। हम्म? उक्तं खलु महोदय, शङ्करा नाम परिव्राजिका। काचित् परिव्राजिका अस्ति, सा परिव्रजनं करोति, नाम काचित् सन्न्यासिनी इत्यर्थः। हा? तस्याः नाम शङ्करा इति अस्ति। तच्छीला नाम परिव्राजनशीला सा अस्ति, तस्याः स्वभावः अस्ति परिव्रजनं करणीयम्। अद्य एकत्र स्थित्वा उपदेशः दातव्यः, पुनः अन्यत्र गत्वा उपदेशः दातव्यः, एवं रीत्या। तर्हि शङ्करा इत्यत्र शं करोति इति विग्रहे शम् इति उपपदे कृ धातोः यदि क्रियो हेत्वादिषु क्रियो हेत्वा क्रियो हे कथं सूत्रं, क्रियो हेतुताच्छील्यानुलोमेषु इति सूत्रेण यदि टप्रत्ययः स्यात्, तर्हि शोककरी इत्यादिवत् शङ्करी इति अनिष्टं रूपं स्यात्। यतः तत्प्रत्ययः टित्, तत्प्रत्ययः यस्य प्रातिपदिकस्य अन्ते भवति तत्प्रत्यय सः तत्प्रातिपदिकं टिदन्तं सम्पद्यते। टिदन्तं यदि सम्पन्नं तर्हि टिड्ढाण इत्यादिना ङी प्रत्ययः स्यात्। ङी प्रत्ययः यदि स्यात् तर्हि तु निश्चयेन अनिष्टं रूपं स्यात्। तादृशम् अनिष्टं न स्यात्। तदर्थमेव नाम अत्र ङीप् न स्यात्, टाप एव स्यात्। तदर्थम् अत्र
टप् प्रत्ययस्यापि बाधः क्रियते, अतः अच् प्रत्ययः एव अत्र भवति। अतः शङ्करा इति रूपं सा सिद्धम् अत्र भवति। यद्यपि पुल्लिङ्गे चेत् तर्हि तु शङ्करः इति शब्दः टप् प्रत्ययेनापि सिद्ध्यति हेत्वादिषु अर्थेषु, शङ्करः। परन्तु स्त्रीलिङ्गे चेत् अनिष्टं रूपं लभ्येत। किं तत्र? शङ्करी तन्नापेक्षितं, शङ्करा इत्येव रूपम् अपेक्षितम्। अतः तदर्थम् एषः अत्र विशिष्टः कश्चन सिद्धान्तः चिन्त्यते, आविष्क्रियते, सूत्रकारस्य धातोः ग्रहणेन अवगम्यते इति कश्चन विशेषः अस्ति। यदि एषः विचारः अवगतः तर्हि वयम् अग्रे गच्छामः। अस्मिन् विचारे यदि कोऽपि प्रश्नः अस्ति तर्हि भवन्तः प्रष्टुमर्हन्ति मान्यः। हरि ओम्। लक्ष्मणन् जी अवगतम्? लक्ष्मणन् महोदयः श्रूयते? अस्तु, चिन्ता नास्ति, मन्ये भवन्तः शृण्वन्तः स्युः। अग्रे गच्छामः। अग्रे सूत्रमस्ति अधिकरणे शेतेः इति। भवताम् अन्येषामपि यदि कोऽपि प्रश्नः स्यात् भवन्तः निस्सङ्कोचं प्रष्टुं शक्नुवन्ति, क्लेशः नास्ति। अ, अस्तु। अधिकरणे सूत्रस्य पदच्छेदं पश्यामः। अधिकरणे इति एकं पदमस्ति, शेतेः इति अपरं पदमस्ति। अधिकरणे इति सप्तमी विभक्तेः एकवचनान्तम् अस्ति। शेतेः इति पञ्चमी विभक्तेः एकवचनान्तम् अस्ति। शेति इति शब्दस्य पञ्चम्यन्तम् इदं भवति। स्टिपा निर्देशः शीङ् स्वप्ने इति धातोः कृतः अस्ति। तर्हि पश्यन्तु, आ, अत्र सूत्रस्य अर्थः न दत्तः अस्ति कौमुद्याम्, अस्माभिः स्वयमेव अवगन्तव्यः। आम्, प्रकृते सुपिस्थः इति सूत्रात् सुपि इति अनुवर्तते। हरतेरनुद्यमनेज् इत्यतः अच् इति अनुवर्तते। धातोः प्रत्ययः परश्च, एते अधिकाराः अत्र सम्बध्यन्ते। आ, अधिकरणे तत्र आम् सप्तम्यन्तमिति उक्तम् एव। अतः अधिकरणमत्र उपपदं नो अधिकरणे इति पदेन निर्दिष्टम् उपपदमत्र अवगन्तव्यम्। तर्हि सूत्रस्य अर्थः कः भवति इति चेत् अत्र पश्यन्तु, व्याख्याता लिखति सुबन्ते अधिकरणवाचिनि उपपदे शीङ् धातोः अच् स्यात् इत्यर्थः। नाम उपपदं सुबन्तमपेक्षितं, परन्तु सुबन्तेषु अपि तद् उपपदम् अधिकरणवाचकं भवेत्। अधिकरणं च भवद्भिः आधारोऽधिकरणम् इति सूत्रेण श्रुतं स्यात् कदाचित् कारकपरिचयसमये। सम्यक्। तादृशे अधिकरणवाचिनि उपपदे अथवा तादृशे अधिकरणवाचके उपपदे शीङ् धातुः स्वप्नार्थकः भवति। शीङ् धातुः अस्मात् धातोः अच् इति प्रत्ययः भवति इति अस्य सूत्रस्य अर्थः भवति। सम्यक्। इदानीम् अत्र उदाहरणानि द्रष्टव्यानि सन्ति, परन्तु ततः पूर्वम् अत्र किञ्चन एकम् उदाहरणं पश्यामः, तदनन्तरं वार्तिकम् अस्ति। अस्तु, अत्र पश्यन्तु। खे शेते इति खशयः इति अस्ति। खम् अर्थात् आकाशम्, तस्मिन् खे।
शेते शेते अर्थात शयनं करोति। शीङ् धातुः अस्ति खलु, कथं तस्य रूपाणि भवन्ति? शेते शयाते शेरते। तर्हि खे शेते इति लौकिकविग्रहः भवति। ख ङि शी आ, इति अलौकिकविग्रहः भवति। ततः अधिकरणे शेते इत्यनेन प्रत्ययः क्रियते अच् इति। तर्हि ख सुबोधात्परादिपदिगतिमेन सुब्लुक् अपि अत्र अवगन्तव्यः। ख शी अ, नाम अच् इत्यस्य अवशिष्यते। ख शी अ इति अवस्थायां सार्वधातुकारधातुकयोः इत्यनेन शी एतस्य ईकारस्य गुणः भवति। ख शे अ। ततः एचोयवायावः इत्यनेन अयादेशः भवति। ख शय अ, ख शय नाम आकाशे एव शयनं करोति यः सः खशयः भवति इति अस्य उदाहरणस्य अस्माभिः अर्थावबोधः करणीयः। समीचीनम्। इदानीम् आकाशे शयनं कः करोति इति तु द्रष्टव्यम्। यदि चिन्तयन्तु कोऽपि इतः देहलीतः केरलं प्रति अथवा दक्षिणभारतं प्रति विमाने उपविष्टः, तर्हि विमानं डयनं कुर्वत् अस्ति। ततः सः तत्र शयनं कृतवान्, शयितवान्। तदा वक्तुं शक्यते एषः आकाशे शयनं करोति। वस्तुतः आकाशे तु न करोति, सः विमाने करोति, परन्तु विमानं कुत्र अस्ति? आकाशे अस्ति। अपरया दृष्ट्या पश्यामश्चेत् वयं सर्वेपि आकाशे शयनं कुर्मः। वयं सर्वेपि खषयाः स्मः सर्वदापि। अतः सर्वेपि वयं सर्वदा आकाशे एव तिष्ठामः। किमर्थं? यतः एषा पृथ्वी अपि आकाशे एव अस्ति खलु। अपि च अस्माकं निर्माणं यैः पञ्चभिः भूतैः जातं वर्तते तेषु एकम् आकाशमपि अस्ति। अतः बहुविधरीत्या अस्य खषयः इति उदाहरणस्य समन्वयनं कर्तुं शक्यते। विशेषेण कस्यचित् प्राणिनः कृते एतत् पदं प्रयुक्तं स्यात्, तत्तु द्रष्टव्यं, वाङ्मये अन्वेष्टव्यम्। अस्तु। इदानीम् अत्र किञ्चन वार्तिकं चर्च्यते। वार्तिकमस्ति पार्श्वादिषूपसङ्ख्यानम् इति। नाम अस्य वार्तिकस्य पदच्छेदं पश्यन्तु। पार्श्वादिषु सप्तमी विभक्तेः बहुवचनान्तं भवति। उपसङ्ख्यानमिति प्रथमान्तं भवति। तत्र वार्तिकस्य अर्थः भवति यत् पार्श्वादिगणे ये शब्दाः केचन पठिताः सन्ति, ते शब्दाः यदा उपपद सुबन्तभूताः अधिकरणवाचकाः च यदा भवन्ति, अथवा अधिकरणात् भिन्नार्थवाचकाः यदा भवन्ति, तदापि शी धातोः अच् प्रत्ययः वक्तव्यः। सम्यक्। अत्र अधिकरणार्थस्य सम्बन्धः नास्ति। कुत्र? पार्श्वादिगणे। किमर्थं? यतः यानि उदाहरणानि अस्माभिः साधयिष्यन्ते तेषु उदाहरणेषु पूर्वपदं तृतीयान्तम् अस्माभिः द्रक्ष्यते। तृतीया च करणे भवति इति वयं जानीमः। सम्यक्। अतः करणादिषु सुबन्तेषु उपपदेषु सत्सु तत्र शी धातोः प्रत्ययः भवति। अत एव व्याख्याता कथयति, पश्यन्तु अत्र। अत्र अत्र पश्यन्तु। अत्र अधिकरणवाचिनि
इति न संबध्यते। सूत्रार्थे यदुक्तं खलु अथवा सूत्रे यदुक्तं किम् अधिकरणे तस्मात् अधिकरणे इति पदात् खलु अर्थः लब्धः कः अर्थः अधिकरणवाचिनी तस्य अर्थस्य अत्र सम्बन्धः नास्ति इत्युच्यते किमर्थं तद् नाम तेषां शब्दानां सः स्वभावः अस्ति यदा भवन्तः तस्य विग्रहं पश्यन्ति अर्थं विचारयन्ति तदा ज्ञायते ओ अत्र तु सुबन्तम् अधिकरणं भवितुं नार्हति इति सम्यक् अतः पश्यन्तु उदाहरणं द्वित्राणि उदाहरणानि पश्यन्तु यथा अग्रे कथयति पार्श्वाभ्यां शेते इति पार्श्वशयः वयं यदा मानवः शयनं करोति अथवा पशवः अपि अस्माकं पार्श्वद्वयं भवति खलु वामपार्श्वं दक्षिणपार्श्वं कदाचित् वयं घण्टाचतुष्टयं घण्टापञ्चकं वा वामपार्श्वं स्वीकृत्य स्वीकुर्मश्चेत् तदा दक्षिणपार्श्वं स्वीकुर्मः कदाचित् वामपार्श्वमपि न स्वीकुर्मः दक्षिणपार्श्वमपि न स्वीकुर्मः उपरि मुखं कृत्वा शयनं कुर्मः परन्तु तादृशः यः कोऽपि यः वामपार्श्वं वामपार्श्वम् आदाय अपि शयनं करोति दक्षिणपार्श्वमपि आदाय शयनं करोति सः पार्श्वशयः भवति हिन्द्यां हिंदी भाषायां वदन्ति बाईं करवट लेकर के सोना दाईं करवट लेकर के सोना जो दोनों करवटों को लेकर के सोता है वह पार्श्वशयः होता है यद्यपि एक कालावच्छेदेन दोनों करवटों से सोना संभव नहीं है परंतु कस्मिंश्चित् किंचित् कालं यावत् सः वामपार्श्वं स्वीकृत्य शेते पुनः दक्षिणपार्श्वं स्वीकृत्य शेते सः पार्श्वशयः इति भवति अतएव विग्रहः क्रियते पार्श्वाभ्याम् अत्र पार्श्वाभ्याम् इति तृतीया विभक्ति अस्ति बहुवचनमस्ति हम्म। अतः पार्श्वभ्यां शी इति स्थिते पार्श्वादीषु उपसङ्ख्यानमिति वार्तिकेन शी धातोः पार्श्वे इति करणे उपपदे सति शी धातोः अच् प्रत्ययः क्रियते पार्श्व शी अ ततः सार्वधातुकारधातुकेतनेन गुणः क्रियते पार्श्वशे अ खषयः इति वदेव तदेव अयादेशः भवति एचोयवायावः इत्यादिकं भवति पार्श्वशयः इति उदाहरणं सिद्धं भवति समीचीनम् एवमेव तदेव यथा मया उक्तं केचन ऊर्ध्वं प्रति मुखं कृत्वा पृष्ठभागम् अधः संयोज्य शयनं कुर्वन्ति अथवा यः कोऽपि करोति सः पृष्ठशयः भवति नाम तदा वाम वामपार्श्वं स्वीकृत्य यदा शयनं कुर्मः अथवा दक्षिणपार्श्वं यदा शयनं स्वीकुर्मः तदा तु पृष्ठस्य स्पर्शः शय्यायां न भवति परन्तु यदा पृष्ठबलं स्वीकृत्य अथवा पृष्ठम् अधः संस्थाप्य यदा शयनं कुर्मः तदा अथवा यः करोति सः पृष्ठशयः इति भवति तर्हि पृष्ठेन शेते इति अत्र विग्रहः भवति तर्हि अत्रापि करणे उपपदे सति शी धातोः अच् प्रत्ययः भवति गुणः अयादेशः इत्यादिकं पूर्ववदेव भवति पृष्ठशयः सः भवति कदाचित् कश्चन न तु वामपार्श्वशयः भवति न च दक्षिणपार्श्वशयः भवति न च पृष्ठशयः भवति सः विपरीतशयनं करोति न उदरम् अधः भवति अन्यत् सर्वं शरीरम् उपरि भवति तादृशः भवति उदरशयः अतः तत्र विग्रहः प्रदर्शितः अस्ति पश्यन्तु मूले एव उदरेण शेते उदरशयः तर्हि अत्रापि उदरेण इति करणे उपपदे सति शी धातोः पूर्वदेव अच् प्रत्ययः भवति धातोः गुणः अयादेशादिकं सर्वं पूर्वत अवगन्तव्यम् उदरशयः इति उदाहरणम् अत्र सिद्धं भवति
सम्यक्। एषः कश्चन अत्र विशेषः। इदानीम् अत्र पुनः किञ्चन वार्तिकम् अस्ति। तद्वार्तिकमपि किञ्चित् विचारयामः। आम्। उत्तानादिषु कर्तृषु इति अस्ति। उत्तानादिषु इति सप्तम्यन्तम् अस्ति, कर्तृषु इत्यपि सप्तम्यन्तम् अस्ति। उत्तान आदिः येषां ते उत्तानादयः तेषु उत्तानादिषु। तर्हि उत्तानादिषु कर्तृषु अस्य नाम वार्तिकस्य अर्थः कः इति चेत्, नाम उत्तानादिगणे ये शब्दाः पठिताः सन्ति ते शब्दाः यदा कर्तृभूताः भवन्ति तेषु उपपदेषु सत्सु शीधातोः कर्तुः अर्थे एव अच् प्रत्ययः भवति। पश्यामः, पश्यन्तु व्याख्याता किं कथयति। पश्यन्तु, अत्र पश्यन्तु। उत्तानादिशब्देषु कर्तृवाच्येषु उपपदेषु शीङः अच् इत्यर्थः, नाम अच् इति प्रत्ययः भवति इति। समीचीनम्। कृतप्रत्ययः अस्ति एषः, अतः कर्तरि कृत् इति अनुशासनमपि अत्र सर्वत्र सम्बद्धं भवति। तत्तु स्पष्टमेव अस्ति। स्पष्टं तेषाम् अस्ति यदि भवन्तः आरम्भात् एतस्य पाठमुद्रणानि श्रुतवन्तः स्युः। आम्, पूर्वज्ञानबलेन मध्ये आगत्य भवन्तः पाठं श्रुत्वा अत्रैव अवगच्छन्तः सन्ति, तदपि सम्यक् उत्तमं, क्लेशः नास्ति। परन्तु क्रमेण कृत्यप्रकरणस्य आरम्भात्, नाम कृतप्रकरणस्य आरम्भात् भवद्भिः सर्वेपि पाठाः एते श्रुताः। तर्हि अधुना उच्यमानः विषयः पूर्णतया भवतां स्पष्टः भविष्यति। अस्तु, तर्हि अग्रे उदाहरणं पश्यामः। किमस्ति? उत्तानः शेते इति उत्तानशयः। उत्तानशयः एतस्य अर्थः, अपि च पृष्ठशयः एतस्य अर्थः समानः एव। कथं? पृष्ठेन शेते इति उक्तं खलु, तदा चेत् पृष्ठभागः अधः भवति, मुखम् उपरि भवति, चित्तभागः उपरि भवति। एवम् उत्तानशयः यः भवति, उत्तानं नाम ऊर्ध्वं, ऊर्ध्वं प्रति यः शयनं करोति तदा अपि तस्य पृष्ठभागः अधः भवति, मुखं चित्तं हृदयम् इत्यादिकं अन्यानि गात्र अन्यत् गात्रम् ऊर्ध्वभागं प्रति भवति। सम्यक्। अतः अत्र उत्तान इति कर्तृपदं भवति। उत्तानः शेते इति विग्रहः क्रियते। उत्तान इति कर्तृपदे उपपदे सति, कर्तरि उपपदे सति शी धातोः उत्तानादिषु कर्तृषु इत्यनेन वार्तिकेन अच् प्रत्ययः भवति। अतः उत्तान शी अच्, अचः अ अवशिष्यते। उत्तान इ, उत्तान शी अ, पूर्वदेव सार्वधातुकार्धातुक इत्यनेन गुणः अयादेशः। उत्तान शे अ, एचो यवयव इत्यनेन क्षन्तव्यः, अयादेशः जातः खलु। उत्तानशय, उत्तानशयः इति रूपं सिद्धं भवति। सम्यक्। अग्रे उदाहरणम् अस्माभिः साधनीयम्। अवमूर्धशयः इति। तर्हि नाम तदेव अवमूर्धशयः एतस्य आदौ, यद्यपि विग्रहः तु एतस्य एवं भविष्यति, अवमूर्धा शेते इति अवमूर्धशयः। अवमूर्धा अवमूर्धानौ अवमूर्धानः एवं रूपाणि भवन्ति। मूर्धन् शब्दस्य रूपाणि राजन् शब्दवत् भवन्ति। राजा राजानौ राजानः। तर्हि अवमूर्धा शेते, अवमूर्धा इति कर्तृपदमस्ति, सः अवमूर्धशयः भवति। मूर्धः कः भवति? ऊर्ध्वभागः, द टाप् आफ् अवर् बाडि, शिरोभागः। उच्चारणस्थानेषु अपि मूर्धः भवति, तन्मुखे उच्चारणस्थानस्य भागविशेषः अस्ति मूर्धः। परन्तु अत्र तु अस्माकं शिरोभागः मूर्धन् इति शब्देन
अवगन्तव्यः। तर्हि पश्यन्तु, आदौ अवमूर्धा इति शब्दस्य विग्रहं कथयति। अवनतः मूर्धा यस्य सः अवमूर्धा। अवनतः नाम हिंदी में बोलेंगे झुका हुआ है, जिसका मूर्धा, मूर्धा मतलब सिर। आई डोंट नो हाउ आई हैव टू स्पीक इन इंग्लिश। जैसे नतमस्तक स्थिति होती है ना, नतमस्तक सन कश्चन। तर्हि अवनतः मूर्धा नाम तादृश नतमस्तकावस्था वर्तते यस्य, तादृश अवमूर्धा यः शेते। तथा कदाचित् शवः भवति खलु मरणानन्तरं केचन निद्रायां तथा गाढनिद्रां प्रविशन्ति, शव इव दृश्यन्ते। श्वासः चलन्ति परन्तु तथा वस्तुतः निद्रावस्था नाम तदेव। अ, नाम वयं कस्मिन् लोके स्मः इति वयमेव न जानीमः तत्। अस्तु, तर्हि सः अवमूर्धा भवति। हम्म। तर्हि अवमूर्धन् कः नकारान्तशब्दः अस्ति अत्र इत्युक्तं खलु, राजन् इति वत्। अवमूर्धन् इति उपपदे सति शी धातोः अच् प्रत्ययः धातोः गुणः अयादेशः न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः अत्र स्मर्तव्यः। अतः अवमूर्धन् शी इति आसीत् खलु, नकारस्य लोपः जातः, अवमूर्ध शी गुणः, अवमूर्ध शे अयादेश, अवमूर्ध शय अवमूर्ध शय इति रूपं सिद्धं भवति। सरलीकृत्य कथयति, अधोमुखः शेते इत्यर्थः। नाम अधः मुखं कृत्वा शयनं करोति यः सः अवमूर्धशयः भवति इति भावः। एषः एतद् वार्तिकस्य इदम् उदाहरणम् अस्माभिः, उदाहरणद्वयं दृष्टं कस्य, उत्तानादिषु कर्तृषु। अन्यानि अपि अत्र कानिचन वार्तिकानि सन्ति, सिद्धान्तगताः च केचन विशेषाः सन्ति। तान् विशेषान् वयम् अग्रिमे पाठे पठिष्यामः। अद्यतने पाठे यदि कोऽपि भवतां प्रश्नः, तर्हि सः उपस्थापनीयः, अन्यथा वयं मङ्गलमुखेन अद्यतनपाठोपसंहृतिं करिष्यामः। अस्तु मान्यः, तर्हि वयं मङ्गलम्। ॐ विश्वानि देव सवितर्तुरितानि परासुव, यद्भद्रं तन्न आसुव। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्ति क्षणैर्पुण्यैर्महर्षिभिरहरतिं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम्। पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकाध्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकृतिभ्यो नमर्षिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृतन्तप्रकरणस्य अस्य अस्माकं क्रमे अष्टाविंश एष पाठः सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयमादाय पुनरुपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः।